नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायाः अच्सन्धिप्रकरणे 11 पाठः। मे मासस्य 10 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। एत्येधत्युट्सु इति सूत्रमधीतम्। तत् किञ्चित् पुनरावर्त्य अग्रे सरामः। एत्येधत्युट्सु अत्र एचि इति अनुवर्तते। तच्च एतेरेव विशेषणं नत्वेधतेः अव्यभिचारात् नापि ऊठः असम्भवात् इति प्राञ्चः। वृद्धिरेचि इत्यतः एचि इति पदं यदनुवृत्तम् अत्र त्रयः पदार्थाः सन्ति अस्मिन् सूत्रे। एति नाम इन् धातुः, एधति नाम एध धातुः, ऊठ् इति सम्प्रसारणम्। तत्र एचि इति कस्य विशेषणम् इति प्रश्नः। एतेरेव विशेषणम्, इन् धातोरेव विशेषणं भवति। यतः इन् धातौ एति इतः यन्ति इत्यादीनि रूपाणि, तत्र एजादीन्यपि रूपाणि भवन्ति, एजादिभिन्नान्यपि रूपाणि भवन्ति। यत्र एजादित्वमस्ति तत्रैव वृद्धिः इति वक्तुम् एतेरेव विशेषणम्, न तु एधतेः अव्यभिचारात्। एतधातोः रूपाणि तु सर्वदा एजादीन्येव, अतः तत्र एचि इति विशेषणं नापेक्ष्यते। नाप्यूठः असम्भवात्। ऊठ् तु कदापि एजादिः न भवति, सर्वदा ऊकाररूप एव भवति, अतः तत्रापि एचि इति विशेषणं न सम्बध्यते इति प्राञ्चः प्रक्रियाकौमुद्याम् इत्यर्थः। अत्र कैयटः एधतेरपि विशेषणम्। मा भवान् प्रेदिधत् इत्यत्र व्यभिचारात्। एध धातोः निजन्तात् लुङ् लकारे एधि लुङ् इति स्थिते च्लि प्रत्ययः, तस्य स्थाने चङ् आदेशः। चङ् परे नौचङ्ग्यपथायाः ह्रस्वः इति ह्रस्वे कृते इध् इति भवति। ततः द्वित्वादिषु कृतेषु इदिधत् इति भवति। तत्र माङ् योगात् आडागमनिषेधे इदिधत् इति रूपम्। स तु एजादिः नास्ति। एजादित्वभिन्ने स्थले वृद्धिः मा भूत् इत्येतदर्थम् एचि इति एधतेरपि विशेषणं भवति इति कैयटः। अत्र कैयटः एधतेरपि विशेषणं मा भवान् प्रेदिधत् इत्यत्र व्यभिचारात्। यद्यपि इदं कैयटपुस्तकेषु प्रायेण न दृश्यते, तथापि क्वचित् दृश्यते एव। न च नौचङि इति ह्रस्वे कृते नायमेधतिः इति वाच्यम् एकदेशविकृतस्य अनन्यत्वात्। तेन न्यायेन इध् इत्यपि एधधातोरेव रूपम्। न च एवमपि अजादेर्द्वितीयस्य इति धिशब्दस्थाने धिधि शब्दादेशे सति वस्नसोरिव प्रकृतिप्रत्ययविभागसम्मोहः इति वाच्यम्। द्विःप्रयोगो द्विर्वचनं षष्ठम् इति षष्ठभाष्ये सिद्धान्तितत्वात्। अन्यथा इहैव निलोपो न स्यात्। यदि धी शब्दस्य स्थाने धिधि शब्दस्य आदेशः, तत्र का प्रकृतिः कः प्रत्ययः इति वक्तुं न शक्यते, तर्हि नेरनटि इत्यनेन निलोपः न स्यात्। अतः द्विःप्रयोगः द्विर्वचनम् इति शास्त्र अङ्गीकर्तव्यम्। अन्यथा इहैव निलोपो न स्यात्। जिघांसति इत्यादौ सनस्सकारेण विशिष्टस्य द्वित्वे कृते कुत्वं च न स्यात्। हन् धातोः कुत्वं क्रियते द्वित्वानन्तरं। यदि प्रकृतिः न ज्ञायते तर्हि धातोः कुत्वं कर्तुं न शक्नुमः। न च अन्तरङ्गत्वात् प्रथमं चङि इति द्वित्वे कृते ह्रस्वो न भवत्येव इति वाच्यम्। ओणेः हृदित्करणेन बहिरङ्गस्यापि नौचङि इति ह्रस्वस्य प्रथमं प्रवृत्तिः इति ज्ञापितत्वात्। एतदपि दृष्टम्। चङि इति अन्तरङ्गं नौचङ्गिपथायाः ह्रस्वः इति बहिरङ्गं बहवपेक्षत्वात्। तथापि नाग्लोपि शास्त्रुदिताम् इति हृदितां ह्रस्वनिषेधः कृतः। अत्र ऊण्र् इति धातुः हृदित् पठितः, तस्य प्रयोजनं तु ह्रस्वनिषेधः एव। तेन ज्ञायते आदौ ह्रस्व एव भवति। अत्र माधवः मा भवान् प्रेदिधत् इत्यत्र नातिप्रसङ्गः। ण्यन्तस्य शब्दान्तरत्वात् एधति ग्रहणेन अग्रहणात्। निजन्तः भिन्नशब्दः, शुद्धधातुग्रहणस्थले निजन्तस्य ग्रहणं न भवति इति माधवस्य वादः।
अतएव हि नभाभूपु कमिगमि इत्यत्र ण्यन्तानां च भारीणाम् उपसंख्यानम् इत्युक्तम्। तत्रैव शब्दान्तरत्वादप्राप्तौ उपसंख्यानम् इति कैयट न्यासकार हरदत्तादिभिः सर्वैरेव उक्तम्। किञ्च न्यधिकस्यापि ग्रहणे उपसर्गात् सुनोति इत्यत्र अभिशावयति इति उदाहृत्य ण्यन्तेन अभेर्योगात् सुनोतिं प्रति अनुपसर्गत्वात् कथं शक्त्वम् इत्याशङ्क्य अभेः प्रकृत्यर्थविशेषकत्वेन समाधानं भाष्यकाराद्युक्तम् असङ्गतं स्यात्। एकः प्रथमः अंशः नभाभूपु इति ण्यन्तानाम् उपसंख्यानं वार्तिककारेण उच्यते, तेन ज्ञायते ण्यन्तस्य ग्रहणं न भवति इति। द्वितीयम् उपसर्गात् सुनोति इत्यत्र ण्यन्तस्य उदाहरणं प्रदर्श्य भाष्यकारेण प्रश्नः पृष्टः, कथं ण्यन्तस्य भवति इति पृष्ट्वा तस्य उत्तरं दत्तम्। तृतीयं तु न च हेरचङि इति लिङ्गात् प्रकृतिग्रहणेन अधिकस्यापि ग्रहणमिति भ्रमितव्यं ज्ञापकस्य कुत्वमात्र विषयकत्वात्। हेरचङि इत्यत्र चङ् भिन्ने हेः कुत्वं विधीयते, किन्तु तत्र किं ज्ञापकं हेश्चङि प्रतिषेध अनर्थक्यम् अङ्गान्यत्वात् इति। ज्ञापकं तु चङो अन्यत्र ण्यन्तेऽपि कुत्वभावस्येति। कुत्वं शुद्धधातोरपि भवति ण्यन्तस्यापि भवति चङ् भिन्नस्थले इत्येव ज्ञापकं, न तु सर्वत्र प्रकृतिग्रहणे ण्यधिकस्यापि ग्रहणम्। तस्मात् युक्तिविरोधात् भाष्यवार्तिकवृत्तिन्यासादिग्रन्थैः पूर्वपरस्वग्रन्थेन च विरोधात् उपेक्ष्योऽयं कैयटः। इयं कैयटपङ्क्तिः न साध्वी इति माधवस्य आशयः। तत्र दीक्षिताः वदन्ति अत्रेदं वक्तव्यम्। वस्तु विशिष्टस्य शब्दान्तरत्वं तावतापि प्रकृतिभागस्य येध्रूपत्वं केनापगतम् इति अवधार्यताम्। सत्यं विशिष्टः निज्विशिष्टः शब्दान्तरम् इति सत्यं, तथापि तत्र या प्रकृतिः तस्य येध्रूपत्वम् अस्त्येव तस्याः। न हि उपैधते इत्यादौ तिङन्तस्य येध्रूपता नास्ति इति प्रकृत्यंशे साहीयते। एधधातोः तिङ् प्रत्यये कृते एधते इति रूपं, तत्र प्रत्ययविशिष्टं शब्दान्तरमेव, तथापि प्रकृतिः एधधातुः इति परिगणय्य एव उपैधते इति वृद्धिः क्रियते। एवमपि अत्र निश्चिति प्रत्ययः प्रत्ययविशिष्टं शब्दान्तरं, तथापि प्रकृतिभावः एधधातुः इति मत्वा अत्रापि वृद्धिः प्रसज्येत इति आक्षेपः। न ह्युपैधते इत्यादौ तिङन्तस्य इध्रूपता नास्ति इति प्रकृत्यंशे साहीयते। तथा च उपसर्गात् सुनोति इति सूत्रे वार्तिकं सिद्धन्तो अवयव अनन्यत्वादिति। तदेव वार्तिककारेण उच्यते अवयव अनन्यत्वं, स एव अवयवः नाम प्रकृतिः सा एव, अतः अत्रापि भवति इति। यत्वभिशावयति इत्यत्र भाष्यविरोधोद्भावनं तद् विपरीतम्। यतः प्रकृतेः सुनोति रूप अनपायात् कैयटमते सिद्धा यथोक्तव्यवस्था। कैयटमते यद्यपि निजन्तं शब्दान्तरं तथापि प्रकृतिः सुधातुरेव इत्यतः उपसर्गात् सुनोति इत्यनेन षत्वं सिद्ध्यति। त्वन्मते तु रूपान्तरत्वेन ण्यधिकस्य अग्रहणात् असङ्गत इव प्रागुक्तव्यवस्था स्यात्। माधवमते एव दोषः, तद्रूपम् अभिशावयति इति रूपं न सिद्ध्यति। को हि एधयति सावयत्योर्विशेषः एधतेः ण्यधिकस्य अग्रहणं सुनोतेस्तु ग्रहणमिति। यदपि ण्यन्तभादीनाम् उपसंख्यानम् उपन्यस्तं तदपि नास्माकं प्रतिकूलम्। विशिष्टस्य शब्दान्तरत्वेन प्रकृत्यंशस्य तु निचा व्यवधानेन उपसंख्यानस्य आवश्यकत्वात्। तत्र दृष्टान्ते ण्यन्तभादीनाम् उपसंख्यानम् इत्यत्र निजन्तात् परस्य धातोः परस्य प्रत्ययस्थनकारस्य णत्वं विधीयते। तत्र प्रकृतिः यद्यपि सैव धातुः, तस्य प्रत्ययनकारस्य च मध्ये निजस्ति इति व्यवधानमस्ति। निजन्तन्तु शब्दान्तरम्, अतः तत्र उपसंख्यानम् अपेक्ष्यते। यत्र तु प्रकृत्यंशे कार्यं क्रियते तत्र उपसंख्यानं नापेक्ष्यते। अतएव न तत्रत्यन्यासादिभिः स्वोक्त्या वा विरोधः, प्रत्युत तवैव विरोधः। षष्ठे भाष्यवार्तिकयोः एत्येधत्योः इति योगं विभज्य एचि इति विशेषितत्वात्। तस्मादिह वृत्तिग्रन्थः माधवग्रन्थश्च असङ्गत एव इत्यभिप्रेत्य वाचष्टे एजाद्योः इति। तथैव सिद्धान्ते एचि इति एतेरपि विशेषणम् एधतेरपि विशेषणम्। Any questions?
let me remind you, there is an assignment for people who did not attend last class. There is an assignment on Etyedhatyutsu. Prodhamanoramoktaritya Etyedhatyutsu iti sutram प्रतिपादनीयम्. कः पूर्वपक्षः कः सिद्धान्तः इति पृष्ठद्वये वा त्रये वा, at maximum of 2 or 3 pages. Okay, arguments made and the replies to those arguments. Okay, so due by end of May. अग्रे सरामः. अक्षादूहिन्या उपसंख्यानम् इति वार्तिकं सिद्धान्तकौमुद्याम् अक्षौहिणी सेना इति उदाहरणम्. अक्ष ऊहिनी इत्यस्ति. तत्र गुणे प्राप्ते तद् बाधित्वा अनेन वार्तिकेन वृद्धिः विधीयते. अक्षौहिणी इति रूपं सिद्ध्यति. अक्षौहिणी इति ऊहः अस्ति अस्य ऊहिनी. अक्षाणाम् ऊहिनी इति विग्रहः. आदौ किं भवति? ऊहः अस्य अस्ति इति ऊहिनी, यथा गुणिनी दण्डिनी इतिवत् इनि प्रत्ययः तस्य स्त्रीलिङ्गे इनि ऊहिनी इति भवति. अक्षाणाम् ऊहिनी अक्षौहिणी इति विग्रहः. परिमाणविशेषविशिष्टा सेना अक्षौहिणी. का नाम अक्षौहिणी? परिमाणविशेषविशिष्टा. So an army of a particular measure is called अक्षौहिणी. सेना विशेषे रूढं पदम्. So even though he gives the vigraha, what is aksha, what is uhini will not matter here, because it is not an word which depends. It is not a yaugika. Yatra yaugikam padam tatraiva vyutpatya arthaha jnayate. If it's a yaugika pada, then looking at the etymology we understand the meaning. Okay, but if it is a rudha pada, we will not understand the meaning looking at the etymology. So here also it is just there for prakriya. The meaning is a particular measure of army. अक्षौहिण्याः प्रमाणन्तु खागाष्टैकद्विकैर्गजैः रथैरेतैर्हयैस्त्रिघ्नैः पञ्चघ्नैश्च पदातिभिः इति महाभारते. So का नाम अक्षौहिणी? अक्षौहिण्याः प्रमाणं तु ख अग अष्ट एक द्विकैः गजैः. The number of elephants is kha. Kham nama shunyam ityartha. It is in Sanskrit we have this very special way of representing numbers by terms. Like say if you say here agaha is parvata, so there are sapta parvataha. So aga represents 7. So kham is akasha, it represents shunya or 0. Ashtau, so and then he tells actual numbers ashta eka dvika. So this is the number, and we always take it sankhyanam vamato gatihi. So from the opposite. Okay, so here we take from here, so it comes left. So the actual number here is 21870. Okay, so that is the number of gajaha. अक्षौहिण्याः प्रमाणं तु ख अग अष्टैक द्विकैः गजैः रथैरेतैः. So rathas are also in the same number. An akshauhini has 4 components: gaja, ratha, ashwa, padati. Right. So elephants, chariots, horses, and foot warriors. So tatra gajaha rathaha etesham sankhya bhavati etavat. Right. सप्तत्यधिक अष्टशतोत्तर एकविंशति सहस्रम गजाः रथाश्च त्रिघ्नैः हयैः. So the number of horses is thrice of this. Okay, त्रिघ्नैः त्रिगुणितैः अश्वैः नाम एतावत् 65,610 अश्वाः. पञ्चघ्नैश्च पदातिभिः. अस्याः संख्यायाः पञ्चगुणितं पदातयः भवन्ति. 1,09,50,300 पदातयः भवन्ति. Okay, so this is one akshauhini. Right. So the amount of one akshauhini is this. So we know the famous thing where, say, in the Mahabharata there were 11 akshauhinis on the Kauravas side and 7 on the Pandavas, so on. तत्तु भिन्नम्. अक्षौहिण्याः कोऽर्थः इति ज्ञातम्. अत्र कथं पदम् इति. अक्ष ऊहिनी इत्यस्ति. पूर्वपदात् संज्ञायाम् अगः इति णत्वम्.
संज्ञायाम् अक्षौहिणी इति संज्ञा सेनाविशिष्टस्य संज्ञा अतः अक्ष ऊहिणी वृद्धौ कृते अक्षौहिणी इति स्थिते पूर्वपदे निमित्तमस्ति षकारः अक्ष इत्यत्र षकारः तस्मात् नकारस्य णत्वं भवति पूर्वपदात् संज्ञायाम् अगः इति सूत्रेण यत्तु प्राचा विगृहीतम् पूर्वतनग्रन्थे प्रक्रियाकौमुद्यां किमस्ति अक्षाणाम् ऊहः समूहः सः अस्ति अस्याः सा अक्षौहिणी आदौ समासः कृतः दीक्षितैः किं कृतम् ऊहः अस्य अस्ति इति ऊहिनी आदौ तद्धितः कृतः ततः अक्षाणाम् ऊहिनी इति समासः प्राचा किं कृतम् आदौ समासः कृतः अक्षाणाम् ऊहः अस्ति सः अस्ति ऊहः नाम समूहः सः अस्ति अस्याः इति अनन्तरं तद्धितोत्पत्तिः प्रदर्शिता तदपि ऊहिनी शब्देन षष्ठी तत्पुरुषः इत्येवं परतयैव कथञ्चिन्नेयम् कथञ्चित् तत्रापि एवमेव व्याख्या कर्तव्या आदौ ऊहिनी शब्दः अस्ति समूहः नाम ऊहः नाम समूहः अस्याः अस्ति इति ऊहिनी ततः अक्षाणाम् ऊहिनी इति कर्तव्यं कथञ्चिन्नेयम् किमर्थम् ऊह शब्देन समासे ततः इनौ तु वृद्धिः न स्यात् इफ् यु फर्स्ट डू द समास अक्षाणाम् ऊहः अक्ष ऊहः इत्यस्ति तत्र किं भवति गुण एव भवति आद्गुणः इत्यनेन अक्षाद् ऊहिन्याम् एव उपसंख्यानं क्रियते अक्षशब्दात् ऊहिनी शब्दे परे एव वृद्धिः विधीयते यदि ऊह शब्दः अस्ति तर्हि अक्षाणाम् ऊहः अक्षोहः इति गुणो भवति ऊह शब्देन समासे तत इनौ तु वृद्धिर्न स्यात् अन्तरङ्गेण गुणेन बाधात् अपवादभूतायाः अपि वृद्धेः ऊहिनी शब्देन विग्रहे चरितार्थत्वात् even though this vriddhi is an apavada to guna it will happen when there is uhini shabda not when there is uha then you do in and then derive uhini thus tatra na bhavati tatha choktam prak innishinaam adgunah savarna dirghatvad iti we have seen this earlier in the paribhasha prakarana apavadah अपवादोपि यद्यन्यत्र चरितार्थः तर्हि अन्तरङ्गेण बाधत एव इति आसीत् कथम् इण्ङिषीणाम् आद्गुणस्य वर्णदीर्घत्वात् इति अयज इ इन्द्रम् इत्यस्ति इण् इट् इट् वहि महिङ् इत्यत्र आत्मनेपदे उत्तमपुरुष एकवचनप्रत्ययः इ इति ग्राम इ इह अत्र इ इति ङि सप्तमी एकवचनप्रत्ययः सर्व इ इत्थम् अत्र इ इति शी जसशी अत्र सर्वत्र आदौ सवर्णदीर्घः भवति वा इ इन्द्रम् इ इह इ इत्थम् इत्यत्र सवर्णदीर्घः भवति वा गुणः अयज इ ग्राम इ सर्व इ इत्यत्र गुणः भवति वा इति प्रश्नः सवर्णदीर्घः गुणस्य अपवादः तथापि समानाश्रये चरितार्थः यत्र उभौ अपि वर्णौ समाने पदे भवतः तत्र सवर्णदीर्घः चरितार्थः अत्र तु भिन्नं पदम् इन्द्रम् इति भिन्नं पदम् अत्र इ इति भिन्नं पदम् एवम् अत्रापि अतः अत्र गुण एव भवति न तु सवर्णदीर्घः इण्ङिषीणाम् आद्गुणः अन्तरङ्गत्वात् यतोहि पूर्वोपस्थितनिमित्तकत्वम् सो दिस् प्रत्यय कम्स् फर्स्ट एंड देन यू हैव अनदर वर्ड सो गुण इज पूर्वोपस्थित निमित्तकत्व and hence अंतरंगा सवर्ण दीर्घ is बहिरंगा अंतरंगत्वात् अत्र गुण एव भवति अयजे इन्द्रं ग्रामे इह सर्वे इत्थम् इति रूपाणि साधितानि तदेव इण्ङिषीणाम् आद्गुणः सवर्ण दीर्घत्वात् भवति अंतरंगत्वात् इति वार्तिकम् एवमेव अत्रापि यदि आदौ समासः क्रियते तर्हि गुण एव भवति वृद्धिर्न भवति अतः आदौ ऊहिनी इति शब्दः निष्पाद्यते अनन्तरं तेन शब्देन समासः क्रियते अग्रिमं वार्तिकमस्ति स्वादिरेरिणोः कः अर्थः स्वात् ईर ईरिणोः स्व शब्दात् ईर शब्दे परे ईरिन् शब्दे परे च वृद्धिर्भवति इति वार्तिकार्थः स्वैरः स्व ईरः स्वैरः स्वेन ईरितुं शीलमस्य इति स्वैरी ईरिन् इत्यत्र स्वैरी ईरिन् इति प्रातिपदिकं तस्य प्रथमैकवचने स्वैरी स्वेन ईरितुं शीलमस्य इति स्वैरी स्वैरिणी स्वैरिन् इत्यस्य स्त्रीलिङ्गे स्वैरिणी एतानि उदाहरणानि मूलस्थानि कौमुद्यामेव सन्ति
स्वादिरेरिणोः इति मनोरमायां किमुच्यते ईर ईरिण्योः इति क्वाचित् कः अपपाठः स्वादिरेरिण्योः इति क्वचित् दृश्यते so he says क्वाचित् कः अपपाठः that पाठ is wrong it is ईर ईरिणोः not ईर ईरिण्योः किमर्थं स्वैरी इति ण्यन्तस्य अस्त्रियां वृद्ध्यभाव प्रसंगात् यदि ईरिण्योः इति उच्यते तर्हि ईरिणी शब्दे परे एव वृद्धिः नाम स्वैरिणी इत्येव भवति स्वैरी इत्यत्र अस्त्रियां ण्यन्तस्य अस्त्रियां वृद्ध्यभाव प्रसंगात् वृद्धिः न स्यात् यदि अत्र साक्षात् ईरिण्योः इति उच्यते तर्हि स्वैरिन् स्वैरी इत्यत्र वृद्धिः न भवति स्वैरिणी इत्यत्र तु इदानीम् ईर ईरिणोः इत्युक्ते स्वैरी इत्यत्र भवति स्वैरिणी इत्यत्र तु नीपः प्राग्भागमाधाय वृद्धिः बोध्या स्वैर ईरिन् ई इत्यस्ति ईरिन् इत्यस्मात् ऋन्नेभ्यो ङीप् इत्यनेन ङीप् तत्र ईरिन् इति प्रकृतिभागमाश्रित्य स्वैरिणी इत्यत्रापि वृद्धिः भवति स्वादिरेरिणोः इति पाठे पुल्लिङ्गेऽपि वृद्धिर्भवति स्त्रीलिङ्गेऽपि भवति यदि ईरिण्योः इति पाठः तर्हि स्त्रीलिङ्गे भवति पुल्लिङ्गे न स्यात् अतः ईर ईरिण्योः इति क्वाचित् कः अपपाठः स्वैरी इति ण्यन्तस्य अस्त्रियां वृद्ध्यभाव प्रसंगात् स्वैरिणी इत्यत्र तु नीपः प्राग्भागमादाय वृद्धिर्बोध्या यत्तु व्याचख्युः लिङ्गविशिष्टपरिभाषया इति तन्निष्फलम् लिङ्गविशिष्ट प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा अस्ति अतः ईरिन् शब्दे गृहीते ईरिणी शब्दस्यापि ग्रहणं भवति इति वक्तुमपि शक्यते तन्निष्फलम् किन्तु परिभाषायाः आश्रयणे फलं नास्ति यतोहि ततः प्रकृतिभागमाश्रित्यैव भवति when you are doing ङीप् the prakriti is still ईरिन् so just like we did in ididhat प्रकृतिभागम् आश्रित्य कार्यं प्रवर्तयितुं शक्नुमः अतः लिङ्गविशिष्टपरिभाषाश्रयणं नापेक्ष्यते अत्र अग्रिमं वार्तिकं प्रादुहोढोढ्येषैष्येषु प्रात् ऊह ऊढ ऊढि एष एष्येषु इति छेदः प्रात् when pra is followed by these there is वृद्धि वृद्धिर्भवति इति वार्तिकार्थः प्रौहः प्रौढः प्रौढिः प्रैषः प्रैष्यः इति उदाहरणानि भवन्ति अत्र ऊह शब्दः कैश्चित् प्रक्षिप्तः भाष्यादौ तु न दृश्यते इति प्राञ्चः प्रक्रियाकौमुद्यां किम् अस्ति ऊह शब्दः अस्ति किल सः प्रक्षिप्तः इट इस् एन् लेटर एडिशन भाष्यादौ न दृश्यते not seen in the bhashya इति प्राञ्चः so that is what the प्रक्रियाकौमुदीकार says इदानीन्तन पुस्तकेषु तु भाष्यवार्तिकयोः ऊह शब्दः दृश्यते एव you can see that I mean they are all not printed books so they were all relying on manuscripts so we do not know how much the Prakriya Kaumudi was somewhere in the 12th century whereas Siddhanta Kaumudi was Bhattoji Dikshita lived in 15th or 16th so in the 300 years we do not know what happened I mean Ramachandra clearly states that it is not seen in Bhashya it is Prakshipta Idanintana Pustakeshu tu but by the time the manuscripts were copied over generations and handed over to Bhattoji Dikshita, he says it is seen everywhere. Bhashyavartikayoho uha shabdaha drishyata eva. So he has included it here. So that's all he has about this. Atra kachit paribhasha udhriyate siddhanta kaumudyameva arthavat grahane nanarthakasya grahanam. न अनर्थकस्य अर्थवत् ग्रहणे यत्र अर्थवत् शब्दस्वरूपं गृह्यते तत्र अनर्थकस्य ग्रहणं न भवति उपस्थितस्य अर्थस्य शब्दं प्रति विशेषणत्व संभवे त्याग अयोगात् इति भावः why is this paribhasha because the question arises because in vyakarana we deal only with shabdas swam rupam shabdasya इति उच्यते शब्दस्य यद् रूपं तस्यैव प्राधान्यं भवति न तु अर्थस्य तथा सति उदाहरणम् अत्र किमर्थम् आगतम् ऊढ इत्यस्ति क्तप्रत्ययान्तः
ऊढवान् इत्यस्ति क्तवतु प्रत्ययान्तः यथा गतः गतवान् तथा ऊढः ऊढवान् इत्यस्ति ऊढ इति क्तप्रत्ययान्तेऽपि ऊढ इत्यस्ति ऊढवान् इति क्तवतु प्रत्ययान्ते अपि ऊढ इत्यस्ति तत्रापि वृद्धिः भवति वा इति प्रश्नः प्रऊढः प्रौढः प्रऊढवान् प्रौढवान् इति वृद्धिर्भवति वा इति प्रश्नः किमर्थं प्रश्नस्य कः आशयः व्याकरणे शब्दस्य एव प्राधान्यं यत्र यत्र ऊढ इति श्रूयते तत्र सर्वत्र वृद्धिर्भवतु इति आशयः अत्र उच्यते अनया परिभाषया न भवति अर्थवत् ग्रहणे अनर्थकस्य ग्रहणं न यत्र ऊढ इति समग्रस्य अर्थवत्वं क्तप्रत्ययान्तस्य ऊढ इत्यस्य अर्थवत्वम् अस्ति तस्य ग्रहणं भवति ऊढवान् इत्यत्र तु क्तवतु प्रत्ययान्तस्य ऊढवान् इति समुदायस्य एव अर्थवत्वं न तु केवल ऊढ इत्यस्य so when it is a part of क्तवतु the part ऊढ does not carry any meaning the dhatu there is vah dhatu the dhatu is meaningful the pratyaya tavatu is meaningful but you are joining a part of that pratyaya the dha there is from the ta of tavatu okay so you are joining you can see it better in gata and gatavan gata ityatra kta pratyayah tasya arthavatvam asti gatavan ityatra ga iti dhatuh ta iti pratyayasya ekah bhagah tatra gata ityasya arthavatvam nasti gam dhatoh asti tavatu iti pratyayasya asti gata iti ekadeshasya arthavatvam nasti एवमेव अत्र ऊढवान् इत्यत्र ऊढ इत्यस्य अर्थवत्वं नास्ति अतः तस्य ग्रहणं न भवति प्रऊढवान् इत्यत्र वृद्धिर्नास्ति इति सिद्धान्तः तत् साधयितुम् अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा आश्रिता दीक्षितैः कथम् इति चेत् उपस्थितस्य अर्थस्य यदा शब्दं शृणुमः तत्र शब्दः अर्थः उपस्थितः भवति शब्दं प्रति विशेषणत्व संभवे so when it can qualify the shabda tyaga ayogat you cannot simply take away the meaning and just take the shabda you take the shabda along with the meaning the shabda might be pradhana and meaning might be gauna but the meaning is still there we do not leave the meaning completely sah shabdah tadarthakah sah shabdah गृह्यते इत्यर्थः तत्र किमुच्यते सिद्धान्तकौमुद्यां कथम् इयं परिभाषा ज्ञायते अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः किं प्रमाणम् इति चेत् व्रश्च इति सूत्रे राजेः पृथक् भ्राजिग्रहणात् ज्ञापकात् व्रश्च भ्रज सृज मृज यजराज भ्राजच्छशां शः इति सूत्रम् सूत्रं पूर्णं न लिखितं वा न लिखितम् सृज मृज यज राज भ्राज इति धातुद्वयम् अस्ति तयोः धात्वोः षकारः मूर्धन्यषकारः आदेशः भवति इत्यर्थः तत्र राजेः पृथक् भ्राजिग्रहणात् ज्ञापकात् राज इत्यस्ति भ्राज इत्यत्रापि राज इत्यस्ति भ राज सो राज इज वन धातु भ्राज इत्यत्रापि राज इत्यस्ति यदि इयं परिभाषा नास्ति if this paribhasha does not operate then if he just says raj ityukte eva bhraj dhatorapi shrutvam bhavati because bhraj also contains raj as a part of it kintu rajehe पृथक् भ्राजिग्रहणं क्रियते पाणिनिना तेन किं ज्ञाप्यते अर्थवद्ग्रहणे नानर्थकस्य ग्रहणं राज धातौ राज इत्यस्य अर्थवत्वम् अस्ति भ्राज इत्यत्र तु राज इत्यस्य अर्थवत्वं नास्ति इट्स ओनली भ्राज which is meaningful not a part of it therefore अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति ज्ञायते by taking bhraj separately Panini conveys that you have to take a meaningful word and not a meaningless part of something else vrashcha iti sutre vrajehe पृथक् भ्राजिग्रहणात् ज्ञापकात् तेन ऊढ शब्देन क्तान्तमेव गृह्यते न तु क्तवत्वन्तस्य एकदेशः so you cannot take the क्तवतु प्रत्ययान्त there प्रोढवान् प्रऊढवान् इति स्थिते गुण एव भवति न तु वृद्धिः प्रोढवान् एतत्तु सिद्धान्तकौमुद्याम् अस्ति सीरदेवस्त्वाः
व्रश्च इति सूत्रे राजेः पृथक् भ्राजिग्रहणम् इह ज्ञापकम् इति. So this Jnapaka which Dikshitar quotes is from Siradeva. Siradeva has written some Vyakarana Grantha. I don't remember which one. Some Vritti Grantha, I think. So there he says that this is a Jnapaka to say that the Paribhasha exists. Nanu etad ayuktam. He says this Jnapaka is not correct. What is Jnapaka? Jnapakam vyartham sad Jnapakam bhavati. That which has no meaning otherwise will be treated as a Jnapaka. Now, if this Paribhasha does not exist, यदि अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा नास्ति तर्हि राजेः पृथक् भ्राजिग्रहणं व्यर्थम्. So taking a bhraj separately is not required. It's a waste, because just by saying Raj, Panini could have, we could have got Shatva even for bhraj. So why say bhraj separately? So saying it separately is vyartha. Vyartham sat jnapayati. Kim jnapayati? Arthavat-grahane nanarthakasya grahanam. So jnapitayam paribhashayam. Once we have this paribhasha, we require bhrajigrahanam separately, because otherwise anarthakatvat tasya grahanam nasyat. Nanu etad ayuktam. He says this is wrong. The jnapaka is wrong. Kimartham? Bhanadina rajina sahacharyat tathabhutasya shatvarthataya bhrajigrahanasya upakshinatvat. So he says the bhrajigrahana has a purpose. It is not vyartha. Only if it is vyartha we can treat it as a jnapaka. He says it is not vyartha. Why? Bhraj iti dhatu dvayam asti. Okay, so there are two dhatus. Ekam tu bhrajra deeptau. Siddhanta Kaumudyam dhatu sankhya ekashityuttara ekashatam. 181. So there is one bhraj which is bhrajra deeptau. There is one more, tu bhrajra deeptau. Meaning is the same. There is twit and it says 823. So there are two bhrajra deeptaus. Now which of these should be taken? In Vrashcha Bhrasja is a question. Vrashcha Bhrasja Srijam Raja iti sutre kasya bhraja dhatoh grahanam bhavati iti prashnaha tada uchyate bhanadina rajina sahacharyat. There is Rajra Deeptau, there is only one. The Raj dhatu is only one. The number is 822 and it is a Bhanadi. Bhanadi is an Antargana. You have the 10 main ganas. Vadi, Adadi, Jahotyadi, etc. Excuse me. So within those ganas we have what are called the Antarganas. Okay, subclasses within the dhatus. Now this Raj belongs to a subclass called Bhanadi. Bhanadina Rajina Sahacharyat Tathabhutasya iva Shatvarthataya. Now Panini includes Bhraj along with Raj to indicate that the same kind. Since Raj is a Bhanadi, it is the Bhanadi Bhraj dhatu which gets Shatva. The Bhrajra Deeptau, which is not a Bhanadi, will not get Shatva. So to indicate that Bhrajigrahanam Upakshinam, so that is the actual purpose of Bhrajigrahana. Okay, so it is purposeful. Even though we may say that Raj Grahanena Bhraj dhatorapi bhavati, tatha ukte kim bhavati, ubhayohu bhavati. Right? Atrapi Raj ityasti, atrapi Raj ityasti. Ubhayohu bhavati. Tatra asyaiva bhavet. Tu Bhrajra Deeptau iti bhanadereva bhavet. Anyasya Bhraj dhatohu na bhavet. Tadartham idam Bhrajigrahanam. Bhanadina Rajina Sahacharyat तथाभूतस्य एव शत्वार्थतया भ्राजिग्रहणस्य उपक्षीणत्वात् नाम उपयुक्तत्वात्. The purpose is there. So once it has some purpose, it is not vyartha. If it is not vyartha, it cannot be a jnapaka. Iti chet vibhrat vibhrak iti rupadvayam hi sadhyam tacca prashchadi sutre rajr iti patitvapi susadham. So he says, why do we need to say that Shatva applies only for one Bhrajra and not for the other Bhrajra? Yada Shatvam bhavati tada vibhrat iti rupam bhavati. Vibhrashu iti sthite tasya jashtve vibhrad tataha vibhrat iti bhavati. Yasya Bhraj dhatoh jashtvam Shatvam nasti, that which is not included in Vrashcha Bhrasja Sutra, tatra Shatvam na bhavati tada
कुत्वं भवति भ्राज इत्यत्र चोः कुः इत्यनेन कुत्वे विभ्राक् इति रूपद्वयं भवति. Okay, so we need to derive two forms from the two bhraj dhatus. Ekasya bhraj dhatoh vibhrat iti rupam bhavet, anyasya tu vibhrak iti rupadvayam bhavet. Vibhrat vibhrak iti rupadvayam hi sadhyam. Tacha vrashchadi sutre rajr iti patitva api susadham. So he says, if that was the purpose, that is, you need the shatva for one dhatu and not for the other, then there is no need to take up bhrajr separately. Okay, srijam brija yaja raja bhraja iti bhraji grahanam na kartavyam. Kim kartavyam? Kevalam rajr iti patyaniyam. Vrashcha bhrajja srijam brija yaja rajr. Ekasya bhrajate rakarasya pragapi datum shakyatva. So he says rajr iti sute अत्रापि टु भ्राज्र इत्यत्रापि राज्र इत्यस्ति, अतः तस्य ग्रहणं भवति, तस्य शत्वं भवति. अस्य का गतिः? केवलं भ्राज्र इत्यस्य इति चेत् एकस्य भ्राजतेः ऋकारस्य प्रागपि दातुं शक्यत्वात्. तत्र ऋभ्राज इति धातुपाठे पठितुं शक्यते. In the धातुपाठ itself he can create a distinction between these two. एकं तु ऋभ्राज इति धातुः, अपरं तु टुभ्राज्र. इदानीं राज्र ग्रहणेन किं भवति? टुभ्राज्र इत्यस्यैव ग्रहणं भवति, ऋभ्राज इत्यस्य ग्रहणं न भवति. विभ्राट् विभ्राक् इति रूपद्वयं हि साध्यं, तच्च व्रश्चादिसूत्रे राज्र इति पठित्वापि सुसाधम्. एकस्य भ्राजतेः ऋकारस्य प्रागपि दातुं शक्यत्वात्. Because the position of an anubandha does not make a difference. As long as that anubandha is there. ऋभ्राज इत्यत्रापि ऋकारः अनुबंधत्वेन अस्ति, सः रुदित्, तेन अलम्. ऋभ्राज इति कः अर्थः? प्रथमे भ्राज धातौ, in the first one ऋकारानुबन्धः पूर्वमेव योज्यते. So you put the ऋकार first and make it ऋभ्राज. So राज्र ग्रहणेन तस्य ग्रहणं नास्ति. Now both problems are solved. So you say vrashcha brajja srijam brajja yaja rajr iti uchyate, तेन केवलस्य राज्र धातोरपि भवति, टुभ्राज्र इत्यत्रापि भवति. We are assuming the paribhasha does not exist. Okay, because this contests that the paribhasha does not exist, we are assuming that the paribhasha does not exist. vrashchadi sutre rajr iti pathyate chet ubhayoh bhavati. Ayam dhatuh ऋभ्राज इति धातुः, तेन अस्य न भवति. तेन ऋभ्राज धातोः विभ्राक् इति रूपं भवति, टुभ्राज्र इत्यस्य विभ्राट् इति भवति. सर्वं सुसम्पन्नम्. एकस्य भ्राजते ऋकारस्य प्रागपि दातुं शक्यत्वात् ऋभ्राज इति. अथवा, or he says, the ऋकार अनुबन्ध is not essential at all for the first भ्राज्र धातु. ऋकारानुबन्धः एव नापेक्ष्यते. एकं तु पूर्वमेव दातुं शक्यते इति एकं समाधानं. द्वितीयं तु तस्य धातोः ऋकारानुबन्धः एव नावश्यकः. भ्राज इति अकारानुबन्धत्वेन एव पठितुं शक्यते. It can as well be akaranta. The ऋकार does not have a special purpose. Why? What is the purpose of ऋकार in a dhatu? ऋदित्. यदि धातुः ऋदित् भवति, तेन किं प्रयोजनम् इति चेत् नाग्लोपि शास्त्रदिताम् इति चङ्परेणौ ह्रस्वनिषेधः भवति. We saw this just in that iti dhatu, right? Ondr dhatu. Wherever a dhatu is ridit, that is has rikara as its anubandha, it has a single purpose. The purpose is to prevent hrasva when followed by chang. Chang parenau hrasvaha nishithyate naglopi shasu riditam. Yadi ridit dhatuh tarhi hrasva nishedha kriyate. Now in bhrajra, if we remove that rikara, then we cannot have hrasva nishedha. ह्रस्व निषेधार्थं ऋकारानुबन्धः आवश्यकः इति चेत् न. भ्राजभास इति विकल्पस्य वाचनिकतया. So there is already a sutra which gives a vikalpa. भ्राजभास इति विकल्पस्य वाचनिकतया ऋकारस्य आत्मनेपद मात्रफलकतायाः वक्ष्यमाणत्वेन तत् स्थाने अकारस्य सुपठत्वात्. So he says, अग्रिमं सूत्रमस्ति नाग्लोपि शास्त्रदिताम् इत्यनेन ह्रस्वः निषिध्यते. अग्रिमं सूत्रमस्ति भ्राजभास इत्यादि. तेन किं भवति?
hrasvah vikalpena uchyate. There is an optional hrasva where the dhatu bhraja is specifically mentioned. Therefore, bhrajra dhatu hrasva nishedhartham riditvam napekshate. Rikara as an anubandha is not required for hrasva nishedha because that dhatu is included in the list of bhrajabhasa and it will get an optional hrasva. Bhrajabhasa iti vikalpasya vasanikataya ऋकारस्य आत्मनेपदमात्र फलकतायाः वक्ष्यमाणत्वेन. The rikara in bhrajra will only be useful for anudattangita atmanepadam. Yatra anudatta swaraha it samyakah bhavati tatra dhatoh atmanepadam bhavati. Atah rikarasya atmanepadamatra phalakatayaः vakshyamanatvena. So the rikara serves only to bring in atmanepada. Tatsthane akarasya supathatvat, which can also be done by saying bhraja. Bhraja ityatra yadi akaraha anudattah tadapi anudattangita atmanepadam iti atmanepadam siddhyati. Ataha to differentiate between the two bhraj dhatus, Panini does not need to include bhraja in Rashchadi Sutra. What he can do is, one is like that, he can say Rajr in Rashchadi Sutra. In the Dhatu Patha, one Dhatu is to Bhrajra, the other one can either be Ribhraja or plain Bhraja without the Rikara at all, which will remove the confusion. Okay. So Tatha Sati Rupadvayam Sadhayitum Shakyate. Kintu Paninihi Tatha na. This is easier as in Lakhu, because he does not need to mention Bhraja separately. In Vyakarana, we always have great value for Laghava. Alpaksharam is the first characteristic of a sutra. As short as possible, without wasting a single syllable. Ardhamatra Laghavena Putrotsavam Manyante Vayyakaranaha. So if there can be a shortening of half a matra, then it will be as delightful to a grammarian as if a son is born, as if there is a birth of a son. So that is, it just indicates the importance which Vaiyakaranas attach to Laghava. So Panini is telling two letters in addition. Bhraja iti Guruna Kathyamanamasti. He could have as well served, achieved his purpose by just saying Rajra and a slight modification in the Dhatu Patha. Instead of doing that, Panini gives Bhrajra separately. That definitely indicates the presence of this paribhasha. That is, arthavat grahane nanarthakasya grahanam iti paribhasha anena jnapyate. Kim jata atra bhrajabhasa iti vikalpasya vachanikataya rikarasya atmanepadamatra phalakatayaha vakshyamanatvena tatsthane akarasya supathatvacha anudattangita atmanepadam iti tat akare anudattattvena pathite api atmanepadatvam siddhyati tadartham rikaraha napekshate. Atha ekaha bhraja dhatuh aparaha tu bhrajra iti dhatuh tatra rajra grahanena tu bhrajra ityasyapi grahanam bhavati. Tatha noktam ityanena jnayate अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्. तस्मात् सीरदेवोक्तं ज्ञापकमपि सम्यगेव तद् ज्ञापकमपि साधु. The contention was that the jnapaka was not good. The paribhasha is not being contested. The paribhasha exists. So is this a jnapaka or not is what was the Purva Paksha. So he says Siradevoktam jnapakamapi samyageva. Atayeva dikshitaihi kaumudyam eva dattam. Tatra paribhasha. Okay. Any questions so far? Praishyaha. So in the same thing, Pradu dhodho teshaishyeshu ante eshya ityasti tatra praishyaha iti udaharanam. Esha sahacharyat eshyopi anavyayam grihyate. So purvam esha ityasti praishaha ityatra. So tat sahacharyat anavyayam avyaya bhinnasyaiva esha shabdasya grahanam. Tena nyantat ishehe ktvolyapi पररूपमेव न तु वृद्धिः. प्रएष्य यथा आगत्य इत्यत्र ल्यप् भवति तथा प्र उपसर्गपूर्वकात्
एष इति इष धातोः ण्यन्तः तस्य क्त्वा तस्य ल्यबादेशे पररूपमेव भवति बिकास् इट् इस् एन् अव्यय एष्य इति ल्यबन्ताव्ययम् अत्र अनव्ययमेव गृह्यते इति उक्तत्वात् अव्ययस्य वृद्धि अव्यये परे वृद्धिः न भवति पररूपमेव भवति एङि पररूपम् इति अवर्णान्ताद् उपसर्गान् एङादौ धातौ परे पररूपं भवति प्रेष्यगतः यत्र अनव्ययं तत्र प्रैष्यः इति भवति अग्रिमं वार्तिकमस्ति प्रवत्सतर कम्बल वसन दशारणानां ऋणे एतेषां प्र ऋणशब्दे परे वृद्धिर्भवति प्रऋणं प्रारणं वत्सतर ऋणं वत्सतरारणम् इत्यादि प्रवत्सतरयति अत्र कालापानुसारिणः वत्सर शब्दमपि पठित्वा वत्सने देयं ऋणं वत्सरारणम् इति उदाहरन्ति अपरे तु वत्स शब्दमपि पठन्ति तत्सर्वं भाष्यादि विरुद्धम् दिस् इस् प्रवत्सतर इत्यस्ति केचन अत्र वत्सर इति पठन्ति वत्सरं नाम संवत्सरः एकं वर्षं सो वत्सरे देयं ऋणं वत्सर ऋणं यद् एकस्मिन् वर्षे प्रत्यर्पणीयं तद् वत्सरारणम् इति केचन उदाहरन्ति अपरे तु वत्स शब्दमपि पठन्ति प्रवत्स वत्सतर इति वत्सऋणं वत्सरणं वत्सारणम् इति पठन्ति सो वत्स वत्सं क्रेतुं यद् ऋणं स्वीक्रियते तद् वत्सारणम् इति तत्सर्वं भाष्यादि विरुद्धम् all that is not in the bhashya only the word vatsatara vatsataraha nama it is a young bull or a heifer that which has just got out of its vatsa vatsaha is a calf the calf which is drinking milk from the mother is vatsa vatsatara is that which has been weaned that is which no longer requires the mother's milk such a calf it is not yet a fully grown bull it's something like a teenager in between so that is called vatsatara okay tat kretum yadrinam tad vatsatararanam अग्रिमं सूत्रमस्ति अन्तादिवच्च योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् so if you are doing an ekadesha that is a single adesha for the two letters पूर्ववर्णस्य परवर्णस्य उभयोः स्थाने यः एकादेशः क्रियते सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् it can either be treated as the ending of the purvapada or the beginning of the parapada यः एकः पूर्वपरयोर् इति अनुवर्तते सो पूर्वसूत्रात् एकः पूर्वपरयोः इति अनुवर्तते यथा संख्यञ्च दट् इस् पूर्वपरयोः पूर्वस्य अन्तः परस्य आदिः इति यथा संख्यञ्च इत्यभिप्रेत्याः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् स्थानिवत् सूत्रेणैव गतार्थमिदं सूत्रम् so he says so this can as well be done through स्थानिवदादेशः since it is still an adesha स्थानिवदादेशः स्थानिवत् पूर्वः अपि स्थानि परः अपि स्थानि अतः पूर्वस्यापि भागः भवितुमर्हति परस्यापि इति शक्यते स्थानिवत् सूत्रेणैव गतार्थमिदं सूत्रम् न च अल्विध्यर्थमिति भ्रमितव्यम् so we cannot argue that this is for alvidhi that is if there is a single letter in the sthani or the adesha which is being taken tadarthamidam iti na bhramitavyam asyapi alvidhau anishtatvat because if it is an alvidhi if it is depending on the single letter which was the sthani then we do not have antadivacha we have it only when we are considering the entire sthani पूर्णतया गृह्यते तस्य अन्तवत् भवति अथवा आदिवत् भवति केवलं तस्य स्थानिनः तस्य वर्णस्य स्थाने अयम् आदेशः इत्युक्ते वर्णरूपः न भवति इट कैनॉट बी अप्लाइड इन अलविधि अन्यथा अयजे इन्द्रम् इत्यत्र सवर्णदीर्घापत्तेः अयज इ इन्द्रम् इत्यस्ति तत्र आदौ गुणः क्रियते अयजे इन्द्रम् गुणः एकादेशः एकारः परस्य आदिवत् अर्थात परः नाम इकारः अयज इ इकारवत् भवति इति यदि उच्यते if we say that this will act like ikara then if we are treating this ekara as ikara atra savarna dirghah syat there should be savarna dirgha right which will not happen because it is alvidhi savarna dirghah alvidhi alvidhau yatha sthanivat bhavah nasti तथा अन्तादिवत् भावः अपि नास्ति अतः इदं सूत्रं पृथक् न कर्तव्यं स्थानिवदादेशो अनल्विधौ इत्यनेनैव एतानि कार्याणि सिद्ध्यन्ति केवलं स्पष्टार्थम् इट इज जस्ट फॉर क्लैरिटी अयज इ इन्द्रम्
आद्गुणः इत्यनेन गुणे कृते अयजे इन्द्रम् इत्यस्ति. सो एकादेशस्य गुणस्य अन्तादिवद्भावेन परस्य आदिवद्भावेन इकाररूपत्वे सति इफ वी ट्रीट इट एज इकार सवर्णदीर्घः स्यात्. तथा च वार्तिकं न वा अर्थात् न भवति. किमर्थम्? अताद्रूप्य अतिदेशात्. अत्र अतिदेशः ताद्रूप्यः न. इट विल नॉट कन्वर्ट एकार इन्टु इकार रूप. Okay, it will just behave as if it is ikaranta or ikaradi or akara ayaja akaranta. Okay, nava atadrupya atideshat. So now let's just see what is the krama in the Kaumudi. So he first starts with upasarga dhriti dhatau, right? Avarnanta upasarga drikaradau dhatau pare vruddhir ekareshah syat. उपार्छति प्रार्छति प्रऋच्छति एवं उपऋच्छति इति स्थिते उपसर्गादृति धातौ इत्यनेन वृद्धिः गुणं बाधित्वा. इट शुड एक्चुअली बी गुण. सो ओवरऑल इन गुण वी हैव वृद्धि. तथा किं वदति? अन्तादिवच्च योऽयम् एकादेशः. वृद्धिः अत्र एकादेशः. उपऋच्छति इति स्थिते आर् इति वृद्धिः रपरः भवति. उरण्रपरः इति. अन्तादिवच्च योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् इति रेफस्य पदान्तत्वे. नौ अत्र आर् इति एकादेशः पूर्वस्य अन्तवत् उप इत्यस्य अन्तवत् भवति. अर्थात् उपार् इत्येव पदम् इति रेफस्य पदान्तत्वे. नौ द रेफा इज एट द एंड ऑफ अ पद. खरवसानयोर् विसर्जनीयः इत्यनेन तस्य रेफस्य खरि अवसाने च परे रेफस्य विसर्जनीयः स्यात् पदान्ते. अत्र चकारः अस्ति खर् वर्णः. सो तस्मिन् परे पदान्तरेफस्य विसर्गः भवति इति विसर्गे प्राप्ते. सो व्हेन देयर इज अ प्रसंग ऑफ डूइंग विसर्ग अन्तवद्भावेन पदान्तरेफस्य न विसर्गः. सो इट सेज यत्र अन्तवद्भावेन रेफस्य पदान्तत्वं तत्र विसर्गः न भवति. वै उभयथर्क्षु कर्तरि चर्षि देवतयोः इत्यादि निर्देशात्. There are Panini Sutras. Ubhayatha Rukshu इत्यस्ति. तत्र उभयथर्क्षु इति पाणिनिना कृतं. गुणादेशः कृतः. तत्र अर् इति एकादेशः. तस्य पूर्वान्तवद्भावे उपर् उभयथर् इति पदं पदान्ते रेफः तस्य विसर्गः स्यात्. किन्तु पाणिनिना विसर्गः न कृतः. एवमेव च ऋषिदेवतयोः इत्यत्रापि चर् इति यदि पदं तर्हि पदान्तरेफस्य विसर्गः न कृतः. अतः अन्तवद्भावेन पदान्तरेफस्य न विसर्गः. यत्र अन्तवद्भावेन रेफस्य पदान्तत्वं भवति तत्र खरवसानयोर् विसर्जनीयः इति न भवति. So this is the krama in the Siddhanta Kaumudi. न विसर्ग इति. Now the Prauಢ Manorama takes the pratika from here. अन्तवद्भावेन पदान्तरेफस्य न विसर्गः. न विसर्ग इति. एतच्च सुखार्थः इत्यादावपि तुल्यम्. सुखेन ऋतः. सुख ऋत इति स्थिते ऋते च तृतीया समासे इत्यनेन वृद्धिर्भवति. सुखार्थः इति तत्रापि तुल्यम्. So everywhere we are doing vruddhi and there is r. So repha is at the end of a pada. Tatra visargah na bhavati. Atra cha karyakala pakshe bahirangatvad asiddham api bodhyam. There is also another way we can prevent the visarga here. Bahirangatvat. The vruddhi is bahiranga. Sukha rita. Okay. Now vruddhi requires sukha shabda and rita shabda and tritiya samasa. Okay. Bahvapekshatvat vruddhi bahiranga. Whereas the visarjaniya just requires repha at the padanta. Therefore it is antaranga. So bahirangatvat antarangye karye kartavye arthat visarge kartavye bahirangasyaha vruddhehe asiddhatvam karyakala pakshe. Because it is in tripadi, karyakala pakshe eva tripadyam paribhashaah pravartante. We have seen this again. Please remember there are two views, yathodesha paksha and karyakala paksha. Yathodesha pakshe tripadyam samyanam paribhashanam va pravrittihi na bhavati. कार्यकाल पक्षे त्रिपाद्यामपि संज्ञा परिभाषस्य प्रवृत्तिः भवति. अतः कार्यकाल पक्षे बहिरंगत्वाद असिद्धमपि बोध्यम्. वृत्तिः बहिरंगत्वाद असिद्धा तस्मात् विसर्गः न भवति इत्यपि बोध्यम्.
न च नाजानन्तर्ये इति निषेधः नाजानन्तर्ये बहिष्टप्रकृतिः इति परिभाषा अस्ति असिद्धं बहिरङ्गन्तरङ्गे इति परिभाषायाः अपवादभूता so this is an exception to the asiddham bahirangam antarange it says ajanantarye achoh anantarye so where the karya one of the karya that is antaranga or bahiranga depends on ach anantarya anantarya of vowels anantarya is being together being next to each other of ach vowels for example iko and achi it depends on ik being right next to ach right so it is ajanantarya karya similarly vruddhi it depends on akara being followed by rikara ajanantarya so najanantarye bahishto prakritihi iti paribhasha asti ajanantarye karye kartavye bahirangasya bahirangatvam nasti ityarthah so bahiranga paribhasha does not apply iti chet yatra antarange bahirange va achoh anantaryam tatra iti haradatta pakshe tat praptavapi so in interpreting this paribhasha najanantarye bahito prakritihi there is a difference haradatta says yatra antarange bahirange va achoh anantaryam when either the antaranga or the bahiranga karya depends on ajanantarya tatra bahirangasya bahirangatvam na bhavati iti haridattah tat praptavapi yatra पश्चात् प्रवर्तमाने अजानन्तर्यम् इति कैयटमते निषेध अप्राप्तेः but kayyata says पश्चात् प्रवर्तमाने the karya which happens later तत्र अजानन्तर्यम् यद्यस्ति तर्हि बहिरङ्गत्वस्य निषेधः now here we are doing vriddhi vriddhi is bahiranga and it is also ajanantarya but it applies first then we are trying to do visarga which is not ajanantarya it is antaranga and not ajanantarya so kayatamate kim paschat pravartamane ajanantaryam yadyasti if the latter karya depends on ajanantarya tatraiva bahirangatvasya nishedhah atra tu पूर्व कार्यस्यैव अजानन्तर्यम् अस्ति बह्वपेक्षत्वेन बहिरंगायां वृद्धौ अजानन्तर्य सत्वेपि even though the vruddhi which is bahiranga has ajanantarya पश्चात् प्रवर्तमाने अर्थात खरवसानयोर विसर्जनीयः it is कार्ये तद अभावात् there is no ajanantarya therefore कैयटमते नाजानन्तर्ये बहिष्टप्रकृतिः इति निषेधः न प्राप्नोति असिद्धं बहिरंगम अंतरंगे इत्यनेन वृद्धेः असिद्धत्वात् विसर्गः न भवति so there are two ways of preventing the visarga there one is a general rule by Paninian nirdesha by taking Paninian prayogas such as upayatharkshu and kartari charshi devatayoh we can derive the rule that antavadbhavena padantare phasya visargah na bhavati अथवा असिद्धं बहिरंगम अंतरंगे इत्यनेन बहिरंगे कर्तव्ये क्षम्यताम् अंतरंगे कर्तव्ये बहिरंगस्य असिद्धत्वम् इत्यपि वक्तुं शक्यते any questions उपसर्गेणैव धातोराक्षेपे कृत्सिद्धे धातौ इति योग विभागेन पुनर्वृद्धि विधानार्थम् कुत्र so he says upasargad rati dhatau right so that is where we are starting if you look at this so we have upasargad rati dhatau so tatra मुच्यते उपसर्गेणैव धातोः आक्षेपे सिद्धे उपसर्गाद् ऋति इति उक्ते उपसर्गः इत्युक्ते धातुः भवति इत्येव किल as long as we say upasarga it means that compulsorily there is a dhatu so why say punah dhatau upasargad ऋति इत्येव सिद्धे ऋकारादौ धातौ इति सिद्ध्यति उपसर्गेणैव धातोः आक्षेपे सिद्धे धातौ इति योग विभागेन पुनः वृद्धि विधानार्थम् पुनः वृद्धि विधीयते वृद्धि is being emphasized twice by the dhatu grahana किमर्थम् इत्यपि उच्यते उपसर्गेणेति यत् क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्ग संज्ञाः सो उपसर्ग संज्ञा
applies only when the pradis, pra, para, etc. are associated with a kriya. So only when there is a dhatu you can have upasarga samya. Therefore, as soon as we say upasarga, it means that there is a dhatu there. So upasargena iva dhator akshepe siddhe dhatau iti yoga vibhagena punarvriddhi vidhanartham. Tena rityakaha iti pakshikopi prakriti bhavaha atra na bhavati. ऋतिपरे अकः प्राग्वत् इत्यस्ति सप्तर्षयः सप्त ऋषयः इति स्थिते ऋतिपरे ऋकारादौ परे अकः अक् वर्णाः प्राग्वत् नाम प्रकृत्या स्युः. देयर इज एन ऑप्शनल प्रकृति भाव सप्त ऋषयः अथवा सप्तर्षयः. अत्रापि उपऋच्छति इति पाक्षिकोऽपि प्रकृति भावः न भवति बिकॉज देयर इज एम्फसिस ऑफ वृद्धि. उपसर्गाद् ऋति इत्युक्ते एव वृद्धिः भवति. पुनः धातौ इत्युक्त्वा पुनः वृद्धौ कृतायां वृद्धिरेव भवति प्रकृतिभावः न भवति इति ज्ञायते. द नेक्स्ट सूत्र वासुप्यापि शलेः. कोऽर्थः अवर्णान्तारुपसर्गात् ऋकारादौ सुब्धातौ परे. Subdhatu is a dhatu which is derived from sub. We also call it as a nama dhatu. Okay, dhatus which are derived from nama padas by adding some sanadi pratyayas like yach or kamyach etc. Avarnanta upasarga drikaradau subdhatau pare vruddhihi ekadeshah vasyat vikalpena vruddhir bhavati. Prarshabhiyati prarshabhiyati prarishabhiyati rishabhaha iva acharati iti kyach pratyayah kyach va kyang va उपमानाद् आचारे इत्यनेन क्यच् प्रत्ययः भवति. अयं सुब्धातुः ऋषभीयति. ऋषभ इति नामपदात् निष्पन्नः. सो अत्र विकल्पेन वृद्धिः प्रार्षभीयति प्रर्षभीयति. प्रार्षभीयति इति शरोचि इति द्वित्वनिषेधः. प्रार्ष इति स्थिते शकारस्य अचोरहाभ्यां द्वे अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वे वास्तः इत्युच्यते. तत् भवति वा इति प्रश्नः. अचोरहाभ्यां द्वे इत्यनेन द्वित्वं भवति वा इति चेत् शरोचि इति द्वित्वनिषेधः. शरोचि परे शर्वर्णस्य अचिपरे न द्वे भवतः. शरः देयर इज अ टाइपिंग एरर. शरो अचिपरे शर्वर्णाः शशस एते अचिपरे न द्वे भवतः. इफ देयर इज एन अच् फॉलोइंग व्हिच इज अकार देयर इज नो द्वित्व. So it is प्रार्षभीयति or प्रर्षभीयति. अग्रिमं सूत्रमस्ति एङि पररूपम्. So all the sutras later have only minor points. There is nothing very detailed about it. So एङि पररूपम् अवर्णान्ताद् उपसर्गात् एङादौ धातौ परे. So when there is upasarga ending with akara is followed by an एङादि धातु पररूपम् एकादेशः स्यात्. प्रएजते प्रेजते उपओषति उपोषति इति उदाहरणानि. प्रेजते तत्र प्रेजते इति एज्रदीप्तौ प्रेजते एजते इत्यत्र एज्रदीप्तौ प्रकर्षेण दीप्यते इत्यर्थः. कंपनार्थस्तु परस्मैपदी. It says कंपने अपि एज्रकंपने इत्यपि धातुः अस्ति किन्तु सः परस्मैपदी. एजते इति न भवति. एजते कंपते इति तु प्राचां व्याख्यानं प्रामादिकमेव. So the in प्रक्रिया कौमुदी द एजते नाम कंपते इत्यर्थः दत्तः. कंपनार्थः परस्मैपदी. अतः प्रेजते इति न भवति प्रेजति इत्येव भवति. प्रेजते इति आत्मनेपदन्तु एज्रदीप्तौ इति धातोः निष्पन्नम्. एङ् एङ् इत्येव सिद्धे परग्रहणम् उत्तरार्थम्. एङि पररूपम् इति न वक्तव्यम्. एङि एङ् इति वक्तुं शक्यते. अवर्णान्ताद् उपसर्गात् एङादौ धातौ परे एङ् एकादेशः भवति. अर्थात् एकारस्य एकारः भवति. एकारे परे एकारः भवति. ओकारे परे ओकारः. पररूपम् इति किमर्थं वक्तव्यं? लाघवमस्ति किल. एङि एङ् तावदेव. एङि एङ् एङि परे अवर्णान्ताद् उपसर्गात् इत्यनुवृत्तिः एङ् वर्णः आदेशः भवति इत्येव सिद्धेः परग्रहणम् उत्तरार्थम्. So in the further sutras, like you have नाव्यक्तानुकरणस्य अत इतः इत्यादि तत्र पररूपम् इति अपेक्ष्यते. अत्रैव कृतम् उत्तरार्थम्. So in latter sutras anyway we require pararupa. So that has been started here itself.
रूपग्रहणं तु चिन्त्यप्रयोजनम् एङि परः इत्येव सिद्धेः like we have ami purvaha ityasya agre sutram purvaha nama purvo varnaha purvarupam ityarthah evameva atra api engi paraha iti vaktum shakyamasit pararupam iti tu chintya prayojanam prayojanam chintyam it has to be thought means he feels that there is no prayojana. Panini could as well have said engi paraha and need not have said pararupam yatha ami purvaha iti. एवे चानियोगे इति अग्रिमं वार्तिकम् नियोगः अवधारणम्. The Vartika says aniyoge, when eva is used in the sense of aniyoga, then there is pararupa instead of vriddhi. Okay. Niyogaha nama avadharanam. The meaning of eva is niyoga or avadharana, that is certainty or ascertainment. Tvameva means definitely you, it is certainly you. So that certainty is the meaning of eva, that is niyoga or avadharana. So when it is used in the sense of aniyoga, when there is no certainty, uncertainty, tadaiva idam pararupam. Avadharanam nama anyayoga vyavachhedaha. To say that nothing else is correct, only that. Okay, that is the sense in which we use eva. Ramaha eva shuraha. Nobody else is a shura. Rama, it is only Rama who is a shura. Okay. So anya yoga vyavachhedaha evakarasya arthaha. Kveva bhokshyase iti udaharanam dattam. Kva eva bhokshyase means where all do you eat? There is no certainty to where you eat. You eat everywhere as you please. Ityarthe kveva bhokshyase iti udaharanam. Tatra evakaraha aniyogaha. There is no certainty as to where he will eat. It actually indicates uncertainty. Kveva bhokshyase. Where all do you eat? Iti aniyoge pararupam bhavati kveva iti. Anavakluptau eva shabdaha. Anavakluptihi nama tadeva aniyogaha. There is no certainty. Aniyoge kim tavaiva. Tavaiva ityukte, it is only yours and not anybody else. So yatra niyogaha avadharanam asti tatra vriddhihi. Tava eva tavaiva iti vriddhihi. Yatra tu aniyogaha nama anavadharanam tatra pararupam kveva bhokshyase. So this is all what is there in the Kaumudi. So what does the Manorama add to it? Niyogo avadharanam iti. Yattu ahuhu. Navakluptau yada drishtaha pararupasya gocharaha. Navakluptihi nama anavakluptihi. When there is, it is seen in the sense of uncertainty, pararupasya gocharaha. So it will get pararupa. Evastu vrishayo vridhe niyame ayam yada bhavet. Yada ayam evakaraha niyame nama niyoge. When it is used to establish a certain rule, tada vridhehe vishayaha. Then it will get vridhi. So this is a shloka which is seen in some vritti grantha. Etena niyojanam nama niyogaha vyaparaha iti vyakhyanam parastam. Some people, they interpret niyoga as niyojanam, to do something. That is vyapara, an effort. Ityarthe kechana vadanti tat parastam. That is wrong. Niyogaha nama avadharanam. Atayeva ayam shlokaha api navakluptau pararupasya niyame vridhihi iti spashtam vadati. Udaharananyapi darshayati. Yadaiva purvam jvalane sharire yada eva yadaiva mamaiva janmantara patakana mamaiva patakaha mama eva ityadi prayoga virodhat. Atra sarvatra niyogaha nama avadharanam ityarthe eva. Vyaparaha ityartha nasti atra. Udahrita vrittistha shloka virodhat. So the vritti shloka, this one also clearly states that. That is niyoga is niyama or avadharana. Langa shakatayanasya tapas tapah karmakasyaiva ityadi sautra prayoga virodhat. So even in the sutras, Panini uses vriddhi when evakara is used for niyama. These are called niyama sutras. Okay. Langaha shakatayanasya. Shakatayanasya mate eva langaha kimapi karyam bhavati. Tapas tapah karmakasyaiva.
अतः सर्वत्र नियोगः नाम अवधारणमित्येव अर्थः. नियोगः व्यापारः इति व्याख्यानं न साधु विरोधात्, because it goes against the prayogas, the Shruti shloka and also the sutra prayogas. Yattu shlokavartikamidam ityahuhu tadrabhasat. And he also says that this shloka is not a vartika. It is just present in some vritti. Vrittistha shloka natu vartikam. So Shakandhadishu pararupam vachyam. I think we will stop here. Okay, we'll stop here. There is still one more class. Atsandhi Prakarana will be over. Okay, so in the next class we'll probably be finishing Atsandhi and then taking up Prakriti Bhava, okay, which is a part of Atsandhi. Okay, so there are two things. First thing, there is no class next week. I'm very sorry that there's a frequent break, but I'm going out of town, so there is no class next week. So I would suggest that all of you in that time sit down and do the assignment on Etyathatyutsu. Anyway, that this time is allotted for Manorama, so you might as well use that time for studying Etyathatyutsu and completing that assignment. Okay, that's thing. First thing, so there is no class next week. We'll be completing Atsandhi Prakarana after that, and there will be a test after we complete Atsandhi Prakarana. Maybe we can do a test as in together with Atsandhi and Prakriti Bhava together, but I'm giving you enough notice so that you can start studying. Probably after June 15th there will be a assignment. I mean, you can either treat it as an assignment or a test on Atsandhi Prakarana. So we'll stop here. Dhyayan dhyayam param brahma smaram smarang guror girah siddhanta kaumudi vyakhyang kurmah praudhamanoramam.